कृष्णबुद्ध्या वा न पश्यति दुर्मते तस्याहं कृतो भावो बुद्ध्यारस्य न लिप्यते आत्मापि सरिमनोगा न हन्तेन निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधा कर्म संग्रह ज्ञानं कर्म च कर्तञ् च त्रिदैवा गुणभेदतः रोचते गुणसाङ्ख्येन यथा वत्सृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकं पृथक्त्वेनापि यज्ञानं नानाभावं श्रुतात्विकात् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं वेत्ति राजसं यत् सुष्ठावते कस्मै कार्ये सक्तमहेतुकम् अतद्बाधं तदाचरन् तामसामुदावृतं नियतं सङ्गरहिता रागद्वेषाश्रितं मृतम् अफलापेषु न कर्म यथा सात्विकमुच्यते यत् कामेषु न कर्म सह कार्येण पुनः क्रियते